संस्कृताय नमो नमः। अहम रेणुजा अस्मि। अंशकालिक सहायक प्राचार्य नागार्जुन उमेश संस्कृत महाविद्यालय तरौनी दरभंगा नगरे अंतर्गत अहम तत्रैव शिक्षकोऽस्मि। साहित्य विषये अद्य शास्त्री द्वितीय खण्डस्य छात्रानु शीर्षकः यदा काव्य प्रकाशोक्तं कर्मणि कुशलः इति लक्षणोदाहरणं दर्पणोक्तदिशा खण्डनीयम्। यदा उत्तरं की ओर अहं गच्छामि। साहित्येषु साहित्यशास्त्रेषु कविषु कविजगतेषु महाकवि विश्वनाथ महापात्रा काव्यशास्त्रे साहित्यदर्पणकारेषु सम्यक् रूपेण कविराजः कर्तारः यथास्थानं महत्वपूर्णमस्ति। महाकवि विश्वनाथ महापात्रस्य साहित्यदर्पणः लक्षणग्रन्थे वर्तते। यदा साहित्यदर्पणग्रन्थे काव्यस्य प्रयोजनं काव्यस्य लक्षणा अभिधा लक्षणा व्यञ्जना गुण शब्दशक्तिः कारिका इत्यादि विलक्षणरूपेण प्रतिपाद्यताम्। यथा पुनः अग्रे कथयामि। कामधेनु गुणा विद्या सर्वदा फलदायिनी प्रवासे मातृ सदृशी विद्या गुप्तधने स्मृतम्। विदेषु धनं विद्या व्यसनेषु धनं मतिः परलोके धनं धर्मः शीलं सर्वत्र वै धनम्। लोभमूलानि पापानि संकटानि तथैव च लोभात् प्रवर्तते वैरभम् अति लोभात् विनिश्यति। यदा अग्रे कथयतु। काव्य प्रकाश करणे रूढौ काव्यलक्षणयामुदाहृतं यत् कर्मणि कुशल इत्यत्र कुशल शब्दः कुशलः दर्भान् लाति आतत्येति व्युत्पत्त्या कुशग्राही रूपर्थे शक्तः दशरूपेर्थे तु लाक्षणिकः। यतः यः मुख्यो अर्थः स्वप्रकृते संभवेन विवेचन कत्वादि साधर्म्य संबंधानि संबंधनं दशरूपमर्थ बोधयति इति चिन्ह प्रश्नवाचक चिन्ह कुशाग्राहित रूपस्य। अर्थात कह रहे हैं कि कुशाग्रा हितस्य अर्थस्य कुशाग्रा ही रूपार्थस्य व्युत्पत्ति लभ्यते त्वेति दक्षरूपस्यैव मुख्यार्थत्वात् शब्दानां मन्यत प्रकृति निमित्तम् अन्यथि व्युत्पत्ति निमित्तम् इति। एवं प्रकारेण यदि व्युत्पत्ति लभ्य एव मुख्य अर्थोस्तदा गौः सेते इत्यत्रापि लक्षणा स्यात्। यतोहि गमेर्डोः सूत्र 67 इति सूत्रेण गमधातोर्डो प्रत्यये कृते निष्पन्नस्य गोशब्दस्य शयनकाले प्रयोगात्। यदि व्युत्पत्तिरेव प्रवृत्ति निमित्त स्यात् अर्थात यदि व्युत्पत्तिरेव प्रवृत्ति निमित्तमिति मन्यते तदापि कुशल इत्यत्र न निर्वाहः। यत्र कौभु वि लसति चालयति कार्याणि इति कुशल शब्दस्य व्युत्पत्त्या दशरूपोऽर्थः गम्यत एव। एवं प्रकारेण अग्रे यथा अतः प्रकाशकारोक्त सम्यग्मिति विवेचनीयम्। अतः
महाकवि विश्वनाथस्य इति उक्ति उत्तमरूपेण विलक्षणं वर्तते। यथा संस्कृताय नमो नमः।